दधानो भास्वत्ताम् अमृतनिलयो लोहित वपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गंगाधर महिषी कामाक्षि भजताम् तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहित वपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गंगाधर महिषी कामाक्षि भजताम् तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहित वपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गंगाधर महिषी कामाक्षि भजताम् तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहित वपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गंगाधर महिषी कामाक्षि भजताम् तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहित वपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गंगाधर महिषी कामाक्षि भजताम् तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत् ताम् अमृतनिलयो लोहित वपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गंगाधर महिषी कामाक्षि भजताम् तमः केतुः मातः तव चरणपद मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहित वपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गंगाधर महिषी कामाक्षि भजताम् तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहित वपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गंगाधर महिषी कामाक्षि भजताम् तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहित वपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गंगाधर महिषी कामाक्षि भजताम् तमः केतुः मातः तव चरणपद्मो
आत्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहित वपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहित वपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहित वपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहित वपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहित वपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहित वपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहित वपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहित वपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहित वपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः
मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी
कामाक्षि भजताम्। तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः। विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन्। गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजताम्। तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः। विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन्। गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजताम्। तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः। विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन्। गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजताम्। तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः। विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन्। गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजताम्। तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः। विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन्। गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजताम्। तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः। विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन्। गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजताम्। तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः। विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन्। गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजताम्। तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः। विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन्। गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजताम्। तमः केतुः मातः तव चरणपद्मो विजयते। दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः। विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन्।
गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः विनम्राणां सौम्यो गुरुरपि कवित्वं
त्वं च कलयन् गतौ मन्दो गंगाधर महिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते दधानो भास्वत्ताम् अमृतनिलयो लोहित वपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गंगाधर महिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते दधानो भास्वत्ताम् अमृतनिलयो लोहित वपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गंगाधर महिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते दधानो भास्वत्ताम् अमृतनिलयो लोहित वपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गंगाधर महिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते दधानो भास्वत्ताम् अमृतनिलयो लोहित वपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गंगाधर महिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते दधानो भास्वत्ताम् अमृतनिलयो लोहित वपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गंगाधर महिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते दधानो भास्वत्ताम् अमृतनिलयो लोहित वपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गंगाधर महिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते दधानो भास्वत्ताम् अमृतनिलयो लोहित वपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गंगाधर महिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते दधानो भास्वत्ताम् अमृतनिलयो लोहित वपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गंगाधर महिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते दधानो भास्वत्ताम् अमृतनिलयो लोहित वपुः
विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः मातः तव चरणपद्मो विजयते दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः।